महान्यासमन्त्रपाठः प्रारम्भः अथ शिखाद्यस्त्रान्तमेकत्रिंशदङ्गन्यासः प्रथमः शिवाय नमः याते रुद्रशिवा तनुरघोरापापकाशिनी तया नस्तनुवासन्तमया गिरिशन्ताभिचाकशीः शिखायै नमः अस्मिन्महत्यर्नवेऽन्तरिक्षे भवा अधि तेषागुं सहस्रयोजने वधन्वा नितन्मसि शिरसे नमः सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याम् तेषागुं सहस्रयोजने वधन्वा नितन्मसि ललाटाय नमः अगुंसशुचिषद्वसुरन्तरिक्षसद्धोता वेदिषदधिर्दुरोणसत् नृषद्वरसदृदसद्व्योमसदब्जा गोजारुतजा अद्रिजारुतम् बृहत् भ्रुवोर्मध्याय नमः त्र्यम्बकं यजामहे सुगन्धिम् पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् नेत्राभ्यां नमः नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च कर्णाभ्यां नमः मानस्तोकेतनये मान आयुषि मानो गोषु मानो अश्वेषुरीरिषः वीरान्मानो रुद्रभामिधोऽवधीर्हविष्मन्तो नमसा विधेमते नासिकायै नमः अवतत्यधनुस्त्वगुं सहस्राक्षसतेषुधे निशीर्यशल्यानां मुखा शिवो नः सुमना भव मुखाय नमः नीलग्रीवाश्चितिकण्ठाः सर्वा अधहक्षमाचराः तेषागुं सहस्रयोजने वधन्वा नितन्मसि कण्ठाय नमः नीलग्रीवाश्चितिकण्ठादिवगुं रुद्रा उपश्रिताः तेषागुं सहस्रयोजने वधन्